वयमद्य सारचूर्णं कथं करणीयम् इति ज्ञास्यामः। अहमत्र 100 ग्रां मितं धान्यकबीजानि स्वीकृत्य विना तैलेन भर्जयन्ती अस्मि। 50 ग्रां मितं जीरकान्, 25 ग्रां मितं मेथिकाः, 10 ग्रां मितं सर्षपान्, 5 ग्रां मितं मरीचीः, कानिचन कृष्णनिम्बपत्राणि, 200 ग्रां मितं रक्तमरीचान् च स्वीकृत्य सर्वान् विना तैलेन भर्जयामि। चमसद्वयं हरिद्राचूर्णं, किञ्चित् हिङ्गुचूर्णं, सर्वान् पदार्थान् मिश्रके चूर्णयामि। इदानीं सारचूर्णः सिद्धः अस्ति। नमस्कारः, पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।